प्रधानमंत्री नरेंद्र मोदी अद्य वीर बाल दिवस कार्यक्रमे सम्मिलितः भवेत्। सिखगुरोः गोविंद सिंहस्य पुत्राणां बलिदान दिवस स्मरणे आचर्यते वीर बाल दिवसः। नौसेनायाम् अद्य सम्मिलितः भवेत् स्टील्थ गाइडेड अर्थात् गुप्त मार्गदर्शक प्रक्षेपास्त्रयुतः विध्वंसक युद्धपोतः इम्फालः। मुंबई नगरे नौसेनायाः जलपोत निर्माणस्थल्यां रक्षामन्त्रिणः राजनाथ सिंहस्य उपस्थितौ भवेत् सम्मिलितः। वित्तमन्त्री निर्मला सीतारामन् अद्य तमिलनाडोः जलोघ प्रभावितस्य थुथुकुडी जनपदस्य कुर्यात् यात्रां जिला प्रशासनेन सह कुर्यात् समीक्षोपवेशनम्। विदेशमन्त्रिणः डॉक्टर जयशंकरस्य रूस यात्रायाः द्वितीय दिवसः। ह्यः रूसदेशस्य प्रमुख रणनीतिकारेण सह उपवेशनं सम्पर्कं बहुपक्षवादं च समेत्य अनेकेषु प्रकरणेषु कृतवान् चर्चाम्। भारत दक्षिणाफ्रीका दलयोः मध्ये प्रथमनिकषस्पर्धा अद्य आरभ्यते। शृङ्खलाद्वयं विजेतुम् अवतरिष्यति क्रीडाङ्गणे अद्य भारतीयं दलम्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी अद्य नवदिल्ल्यां भारतमण्डपे वीर बाल दिवस कार्यक्रमे भागग्रहणं कुर्यात्। एतस्मिन् अवसरे प्रधानमन्त्री मोदी यूनां पदसञ्चलनकार्यक्रमाय हरितपताकां प्रदर्शयेत्। वीरबाल दिवसः सिख गुरोः गोविंद सिंहस्य पुत्रयोः साहिबजादा बाबा जोरावर सिंहः बाबा फतेह सिंहः इत्यनयोः बलिदान दिवसरूपेण आचर्यते। गतवर्षे जनवरी मासे श्री गुरु गोविंद सिंहस्य प्रकाशपर्वावसरे प्रधानमन्त्री डिसेम्बर मासस्य 26 दिनाङ्के वीरबाल दिवसत्वेन आचरितुं घोषणां कृतवान् आसीत्। तत्र वीरबाल दिवसाधारितम् एकं चलच्चित्रमपि प्रदर्शयिष्यते। माय भारत माय गोव पोर्टल इत्यत्रापि विभिन्न प्रतियोगितानाम् आयोजनं भवति। भारतीय नौसेना डॉकयार्ड इति अद्य मुंबई नगरे स्वीयं नवीनतमं स्टील्थ गाइडेड मिसाइल विध्वंसक इम्फाल इत्येतं युद्धपोतं निजसमूहे समावेशितुं सज्जितमस्ति। अत्रान्तरे आयोक्ष्यमाणे कार्यक्रमे रक्षामन्त्री राजनाथ सिंहः मुख्यातिथित्वेन सम्मिलितः स्यात्। ध्येयं यत् युद्धपोतमेतत् स्वदेशीरूपेण भारतीय नौसेनायाः सांस्थानिकसङ्घटनेन युद्धपोतेन सज्जितमस्ति। एतस्य निर्माणं मुम्बईस्थितं मझगांव डॉक लिमिटेड इत्यनेन समवायेन कृतमस्ति। अवधेयास्पदमस्ति यत् इम्फाल विध्वंसकः प्रथमः युद्धपोतः अस्ति यस्य नाम उत्तरपूर्वक्षेत्रस्य नगर नाम्ना नियतमस्ति। यद्धि राष्ट्रीय सुरक्षा संप्रभुता समृद्ध्यर्थं क्षेत्रस्य महत्त्वं द्योतयति। नौसैनिकसमूहे समावेशं गतः इम्फालाख्यः युद्धपोतः एकः अत्याधुनिकः युद्धपोतः अस्ति। एषः युद्धपोतः आत्मनिर्भर भारतस्य राष्ट्रीयदृष्टिकोणदिशि भारतस्य समेधमानायाः पोतनिर्माणक्षमतायाः प्रमाणभूतः अस्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः संसदः स्वीकृतापराधिकविधिभ्यः स्वीकृतिः प्रदत्तवती। राष्ट्रपतिः भारतीय न्यायसंहिता, भारतीय नागरिक सुरक्षा संहिता, भारतीय साक्ष्य विधेयकेषु च हस्ताक्षरमपि कृतवती। विदेशमन्त्री डॉक्टर एस जयशंकरः रूस यात्रायाः अद्य द्वितीयं दिनमस्ति। विदेशमन्त्री गतदिने रूसदेशस्य प्रमुखैः रणनीतिकारैः समं समुपवेशनं समाचरितवान्। अत्रान्तरे नेतृद्वयोः मध्ये सम्पर्क बहुपक्षवाद सन्निभेषु विषयेषु चर्चा समाचरिता। अत्रान्तरे पुनर्सन्तुलनस्य महत्त्वे उदीयमाने विभिन्न ध्रुव विषये अपि चर्चा समाचरिता। यात्रावधौ विदेशमन्त्री रूसदेशस्य उपप्रधानमन्त्रिणा अथ उद्योग व्यापार मन्त्रिणा डेनिस मेंटुरोव इत्यनेन सह आर्थिकप्रकरणेषु विचारं कृतवान्। तावत् विदेशमन्त्री रूसदेशस्य विदेशमन्त्री सर्गेई लाव्रोव इत्यनेन सह अपि द्विपक्षीय बहुपक्षीय अन्ताराष्ट्रीय प्रकरणेषु चर्चां समाचरेत्। विदेश मंत्रालयस्य अनुसारं यात्रावधौ देशद्वयमध्ये
पारस्परिक संपर्क सांस्कृतिक आदान प्रदानेषु विशेषतया बलं प्रदास्यते। प्रधानमंत्री नरेंद्र मोदी वतन को जानो इत्येतस्य कार्यक्रमस्य अंतर्गतं गतदिने जम्मूकश्मीरस्य 250 छात्रैः समं संवादं समाचरितवान्। ध्येयं यत् जम्मूकश्मीरस्य समेषां जनपदानां वञ्चितपृष्ठभूमिगतस्य क्षेत्रस्य प्रायः 250 छात्राः देशस्य यात्रां कुर्वन्ति। जम्मूकश्मीरस्य इमे छात्राः जयपुर, अजमेर, दिल्ली स्थलानां यात्रां कृतवन्तः। तमिलनाडोः राज्ये अतिवृष्टेः अनन्तरं स्थितिं समीक्षितुं गतदिने प्रधानमंत्री कार्यालये एकम् उच्चस्तरीयम् उपवेशनं समाचरितं। सूत्रानुसारं सम्मेलने सहायता पुनर्वास कार्याणि समीक्षितानि। राज्याय सहायता प्रदानमुद्दिश्य अपि चर्चा तत्र संजाता। राष्ट्रीय आपत् प्रतिकार मोचन बलेन सह उदग्रयानानाम् अथ सैनिकानां तत्र इतोपि अधिक प्रकल्पनाय अपि उपवेशने चर्चा समाचरिता। सममेव राज्ये वृष्टिजलौघ कारणेन दुरापन्नक्षतेः समीक्षणाय अन्तर्मन्त्रालयीय केन्द्रीयदलस्य यात्रामालक्ष्य अपि चर्चा विहिता। मध्यप्रदेशस्य मोहन यादव प्रशासनस्य मन्त्रिमण्डलविस्तारः अभवत्। भोपालस्थिते राजभवने शपथग्रहण समारोहे राज्यपालेन मंगूभाई पटेलेन विधायकेभ्यः मन्त्रिपदस्य शपथं प्रतिशावितम्। अस्मिन् अवसरे 28 मन्त्रिणः शपथं स्वीकृतवन्तः। एतेषु 18 मन्त्रिणः मन्त्रिमण्डले, 6 स्वतन्त्रप्रभारयुताः राज्यमन्त्रिणः, 4 च राज्यमन्त्रिणः सम्मिलिताः सन्ति। मिचोंग चक्रवातस्य अनन्तरं दक्षिणवर्ती तमिलनाडुराज्ये जलौघस्थितिः भयावहा सञ्जाता, यत्र केन्द्रप्रशासनं स्थितिं सजवं सन्धारयति। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या तमिलनाडुराज्ये जलौघस्थितिं समीक्षितुं राज्यं गमिष्यति, अथ जनपदप्रशासनेन समं समीक्षोपवेशनं समाचरिष्यति। नवदिल्ली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य वास्तुशास्त्र विभागेन देहरादून स्थितस्य हिमालयीय विश्वविद्यालयेन अथ संस्कृतायाम् इत्यनेन विश्व हिंदू परिषत् समूहेन संयुक्तरूपेण दिसंबर मासस्य 27 दिनाङ्के श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य स्वर्णजयन्ती सभागारे एकम् अन्ताराष्ट्रीय सम्मेलनम् आयोक्ष्यते। एतस्य सम्मेलनस्य विषयः अस्ति वर्ल्ड पीस एंड हार्मनी इन वैदिक लिटरेचर, अर्थात् वैदिक साहित्ये विश्वशान्तिः सद्भावः च इति। एतस्मिन् सम्मेलने भूतपूर्वः शिक्षामन्त्री डॉक्टर रमेश पोखरियाल निशंकः, महर्षि यूनिवर्सिटी ऑफ मैनेजमेंट इति संस्थानस्य अध्यक्षः डॉक्टर टोनी नादरः, नीदरलैंड स्थितस्य महर्षि वैदिक यूनिवर्सिटी इत्यस्य संस्थानस्य कुलपतिः डॉक्टर जोस लुईस, आयोजक विश्वविद्यालयस्य कुलपतिः डॉक्टर मुरली मनोहर पाठकः, विभागाध्यक्षः डॉक्टर देवीप्रसाद त्रिपाठी, अन्ये च गणमान्यजनाः च सहभागं करिष्यन्ति। अत्रावसरे शोधकर्तारः सम्मेलनस्य मुख्यविषयमधिकृत्य स्वशोधपत्राणि प्रस्तोष्यन्ति। नाइजीरिया देशस्य उत्तरमध्यवर्ती राज्ये दुरापादिते आक्रमणे मृत्युङ्गतानां संख्या समेध्य 6,100 सञ्जाता। अत्र आक्रमणे 300 जनाः च व्रणिताः सूच्यन्ते। अवधेयं यत् नाइजीरिया देशस्य उत्तरमध्यक्षेत्रम् अनेकजातिसमन्वितं धार्मिकरूपेण च विविधतायुतं क्षेत्रमस्ति। कतिपयवर्षेषु एव तत्र साम्प्रदायिकसङ्घर्षेषु सहस्राधिकं जनाः मृताः जाताः। इतः पूर्वं मे मासे कृषक-पशुपालकयोः मध्ये सङ्घर्षः सञ्जातः आसीत्, यत्र शताधिकाः जनाः निधनं गताः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।